श्रीदत्तस्तवम् ॐ श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीपादवल्लभनृसिंहसरस्वते श्रीगुरुदत्तात्रेयाय नमः दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नातिहरं वन्दे स्मर्तृगामी स नोऽवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्म तृगामी सनोवतु शरणागतदीनाता परित्राणपरायणं नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्धहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकी कीर्तिविवर्धनम् भक्ताभीष्टप्रदं वन्दे स्मतृगामी स नोऽवतु शोषणम् पापपङ्कस्या दीपनम् ज्ञानतेजसः तापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मतृगामी सनोवतु जन्मसंसारबन्धुघ्नं स्वरूपानन्ददायकं निःश्रेयसप्रदं वन्दे स्मतृगामी सनोवतु जयलाभयसः कामा यस्तवं भोगमोक्षप्रदस्येमं प्रपठेत् सुकृति भवेत् इति श्रीदत्तस्तवं सम्पूर्णम्